ॐ नमो भगवते वासुदेवाय। ॐ नमो नारायणाय। श्रीमन्नारायणीयं दशकं 23 श्लोका 7। तस्मै मृणाल धवलेन तस्मै मृणाल धवलेन सहस्रशीर्ष्णा सहस्रशीर्ष्णा तस्मै मृणालधवलेन सहस्रशीर्ष्णा तस्मै मृणालधवलेन सहस्रशीर्ष्णा रूपेण रूपेण बद्धनुति बद्धनुति सिद्धगण आवृतेन आवृतेन बद्धनुति सिद्धगणावृतेन बद्धनुति सिद्धगणावृतेन रूपेण बद्धनुति सिद्धगणावृतेन रूपेण बद्धनुति सिद्धगणावृतेन तस्मै मृणालधवलेन सहस्रशीर्ष्णा रूपेण बद्धनुति सिद्धगणावृतेन तस्मै मृणालधवलेन सहस्रशीर्ष्णा रूपेण बद्धनुति सिद्धगणावृतेन प्रादुर्भवन् अचिरतः अचिरतः नुतिभिः प्रसन्नः नुतिभिः प्रसन्नः प्रादुर्भवन्नचिरतो नुतिभिः प्रसन्नः प्रादुर्भवन्नचिरतो नुतिभिः प्रसन्नः दत्त्वा आत्मतत्त्वम् अनुगृह्य तिरोदधाथ अनुगृह्य तिरोदधाथ प्रादुर्भवन्नचिरतो नुतिभिः प्रसन्नः दत्त्वात्मतत्त्वमनुगृह्य तिरोदधाथ प्रादुर्भवन्नचिरतो नुतिभिः प्रसन्नः दत्त्वात्मतत्त्वमनुगृह्य तिरोदधाथ तस्मै मृणालधवलेन सहस्रशीर्ष्णा रूपेण बद्धनुति सिद्धगणावृतेन प्रादुर्भवन्नचिरतो नुतिभिः प्रसन्नः दत्त्वात्मतत्त्वमनुगृह्य तिरोदधाथ तस्मै मृणालधवलेन सहस्रशीर्ष्णा रूपेण बद्धनुति सिद्धगणावृतेन प्रादुर्भवन्नचिरतो नुतिभिः प्रसन्नः दत्त्वात्मतत्त्वमनुगृह्य तिरोदधाथ तस्मै मृणालधवलेन सहस्रशीर्ष्णा रूपेण बद्धनुति सिद्धगणावृतेन प्रादुर्भवन्नचिरतो नुतिभिः प्रसन्नः दत्त्वात्मतत्त्वमनुगृह्य तिरोदधाथ तस्मै मृणालधवलेन सहस्रशीर्ष्णा रूपेण बद्धनुति सिद्धगणावृतेन प्रादुर्भवन्नचिरतो नुतिभिः प्रसन्नः दत्त्वामृततत्त्वमनुगृह्य तिरोदधात